द्रापे अंधसस्पते दरिद्रन्नीललोहिता येषां पुरुषाणां येषां पशूनां माभेर्मा रोमो येषां किञ्चनाममत् या ते रुद्रशिवातनोः शिवा विश्वाहभेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागुं रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिं यथा न शमसद्विपदे चतुष्पदे विश्वं पुष्टम् ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनो मयस्कृती क्षयद्वीराय नमसा विधेमते यच्चञ्चयोश्च मनुरायजे पिता तदश्याम तव रुद्रप्रणीतौ मानो महान्तमुतमानोऽर्भकम् मा न उक्षन्तमुतमानउक्षितम् मानोऽवधीः पितरम् मोतमातरं प्रियामानस् तनुवो रुद्ररीरिषः मानस्तोकेतनये मान आयुषि मानो घोषो मानो अश्वेषुरीरिषः वीरान्मानो रुद्रभामितोऽवधी हविष्मन्तो तमसा विधेमते आरात्ते गोघ्न उत पूरुषग्ने क्षयद्वीराय सुम्नमस्मेते अस्तो रक्षा च नो अदि च देव ब्रूह्यदा च न शर्म यच्च द्युपर्गाः स्तुहि श्रुतं गर्तसदम् युवानं मृगन्न भीम उपहत्नुमुग्रम् मृडाचरित्रे रुद्र स्तवानो अन्यन्ते अस्मन्निव पन्तु सेना आह परिणो रुद्रस्य हेतिर्वृणक्तो परित्वेषस्य
दुर्मतिरघायोः अवस्तिरा मघवद्भ्यस्तनुष्व मीड्वस्तोकायतनयाय मृडया मीडुष्टमशिवतमा शिवो नः सुमना भव परमे वृक्ष आयुधं निधाय कृत्तिं वसान आचरा पिनाकम् बिभ्रदागहे विखिरिदविलोहिता नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोन्यमस्मन् निवपन्तु ताः सहस्राणि सहस्रदा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृती